नमस्कार भक्तजनों। भक्तों, तुलसी मंत्र जैसा कि आप जानते हैं एक शक्तिशाली मंत्र है। तुलसी के लिए उच्चारित किया जाता है तुलसी मंत्र। तुलसी भगवान विष्णु और उनके अवतार श्री कृष्ण की पूजा के लिए उपयोग में लाया जाता है। यह मंत्र विशेषकर उन लोगों के लिए जिनके जीवन में काफ़ी समस्याएं और कष्ट हैं, उनके लिए इसका उच्चारण अति उपयोगी होता है। आइए इसका उच्चारण करते हैं। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लव पुष्प भृंग मृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्दे नमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्प भृङ्गमृगादिभिर्माधव केलिकुञ्जाः। मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्देनुमस्ते चरणारविन्दम्। त्वदाज्ञा पल्लवपुष्पभृङ्गमृगादिभिर्माधव केलिकुञ्जाः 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 मध्वादिभिर्भान्ति विभूष्यमाणाः वृन्देनुमस्ते चरणारविन्दम्। अर्थात हे तुलसी माँ, मैं आपके चरण कमलों को श्रद्धा से नमन करता हूँ। आपके आदेश के कारण जिस वन में भगवान माधव अपनी लीला करते हैं, वे खिलते हुए फूलों, भौरों, हिरणों और अन्य भाग्यशाली प्राणियों, फूलों और पक्षियों के साथ शानदार दिखते हैं। भक्तों, इस मंत्र का उच्चारण करने से न केवल तुलसी माँ का अपितु भगवान कृष्ण का आशीर्वाद भी आपको प्राप्त होता है। आपके जीवन में सभी प्रकार की ऐश्वर्य आपको प्राप्त होते हैं। कभी कारोबार में, व्यापार में हानि नहीं होती। स्वास्थ्य एकदम ठीक रहता है। संतान प्राप्ति होती है। बुरी नज़र वालों से बचाव होता है। तो सभी भक्तजन एक साथ मिलकर मेरे साथ सच्चे श्रद्धा भाव से कहिए, जय माँ तुलसी।